नदिक्रावन्नोकारशं जिष्णोरस्पस्य वाजिनः सुरभिणामुकाकरोतु प्रणआयोगं चिदार्षद दध्नास्तपजामि नदिस्नानान् समर्पयामि नदिक्रावन्नोकारशं जिष्णोरस्पस्य वाजिनः सुरभिणामुकाकरोतु प्रणआयोगं चिदार्षद दध्नास्तपजामि नदिस्नानान् समर्पयामि नदिस्नानानन्तरम् ओम शुक्रमसे ज्योतिरसि तेजोसि देवो वत्सविदोत्पन्न तच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येनास्तपयामि शुक्रमसे ज्योतिरसि तेजोसि देवो वत्सविदोत्पन्न तच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येनास्तपयामि आज्यस्नानान् समर्पयामि आज्यस्नानानन्तरं मधुवातावृतागिते मधुक्षरन्ति सिन्धवः माध्वीर्णस्सन्पोषसीः मदनक्तमदोषसे मदमत्पार्थिवगमृजः मदोद्यौरस्तनप्रिताः मधुमान्नो वनस्पतिर्मधुमागमस्तु सूर्यः माद्वीर्घावोपवन्तुनः मधुनास्तपयामि मधुस्नानान् समर्पयामि मधुवातारदागते मधुक्षरन्ति सिन्धवः माध्वीर्णस्सन्पोषसीः मदनक्तमदोषसे मदमत्पार्थिवगमृजः मदोद्यौरस्तनप्रिताः मधुमान्नो वनस्पतिर्मधुमागमस्तु सूर्यः माध्वीर्घावोपवन्तुनः मधुनास्तपयामि मधुस्नानान् समर्पयामि मधुस्नानानन्तरम् ओम स्वादुपवस्वदिव्याय जन्मने स्वादुरिन्द्राय स्वहवीतुनाम्ने स्वादर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमागं मधाभ्यः शर्करयास्तपयामि ओम स्वादुपवस्वदिव्याय जन्मने स्वादुरिन्द्राय स्वहवीतुनाम्ने स्वादर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमागं मधाभ्यः शर्करयास्तपयामि रमेश्वर प्रीत्यर्थं शर्करयास्तपयामि या फलनीर्या अबला पुष्पायाश्च पुष्पणीः बृहस्पति प्रसूदास्तानो मञ्चन्द्वगम्मसः हलोदकेनास्तपयामि या फलनीर्या अबला पुष्पायाश्च पुष्पणीः बृहस्पति प्रसूदास्तानो मञ्चन्द्वगम्मसः हलोदकेनास्तपयामि पंचामृतस्नानानन्तरम्